शब्दाद्व्योम ततः ससर्जिथ विभो स्पर्शन्ततो मारुतम्। शब्दाद्व्योम ततः ससर्जिथ विभो स्पर्शन्ततो मारुतम्। तस्माद्रूपमतो महोऽथ च रसन्तोऽयं च गन्धं महीम्। तस्माद्रूपमतो महोऽथ च रसन्तोऽयं च गन्धं महीम्। एवं माधव पूर्वपूर्वकलनादाद्याद्यधर्मान्वितम्। एवं माधव पूर्वपूर्वकलनादाद्याद्यधर्मान्वितम्। भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात्। भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात्।